गुरुर्ब्रह्मा गुरुर्विष्णुर् गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नमः सर्वेभ्यः सुस्वागतं च। तत्र कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य अंगभूतमिदं स्कूल ऑफ शास्त्रिक लर्निंग शास्त्रविद्या गुरुकुलमिति अंगभूतमस्ति। तस्य अंतर्गततया केचन उपक्रमाः शास्त्र संवर्धन प्रचारण प्रसारण उपयोगिकाः केचन उपक्रमाः तत्र आयोज्यन्ते। तेषु अन्यतमः अयम् उपक्रमः शास्त्रदीपिकाख्यः शास्त्रव्याख्यानमालारूपः अयम् उपक्रमः। अद्यैव अस्य आरम्भः अस्ति। तत्र अस्माकं मार्गनिर्देशकाः भवन्ति अस्माकं कुलगुरवः आचार्याः पेन्ना मधुसूदन महाभागाः। एवमेव अस्माकं स्कूल ऑफ शास्त्रिक लर्निंग इत्यस्य विभागस्य संचालकाः आचार्याः पराग जोशी महाभागाः। एतेषां मार्गदर्शनेन अस्माभिः एतादृशाः कार्यक्रमाः आयोज्यन्ते। तत्र प्रप्रथमोऽयम् उपक्रमः नाम इयं व्याख्यानमालायाम् इदं व्याख्यानम् आदिमम् अस्ति। तत्र अस्य आरम्भात् प्राक् तत्र वैदिकमङ्गलाचरणेन अस्य आरम्भः भवतु इति तत्र वैदिकमङ्गलाचरणार्थम् अस्माकं अमित भार्गव महाभागः तत्र प्रार्थ्यन्ते। हरि ओं तद्विष्णोः पारमं पादगुं सदा पश्यन्ति सूरया दिवि विषविपुरितानि पारसु जपतरतन् आवा। हरि ओं। धन्यवादाः आचार्य। अद्य व्याकरणे लघुमञ्जूषायां कर्तृविचारः इति विषयम् अधिकृत्य अस्माकं अध्यापकाः तत्र कार्तिकभागवतमहाभागाः तत्र प्रार्थ्यन्ते यत् तेषां व्याख्यानं तत्र यथा समयं यथाशक्ति च कुर्वन्तु इति। सर नमस्ते सर। सर కొంచెం आरभ्य वा? गुरुभ्यश्च ग्रहेभ्यश्च मया बद्धोऽयमञ्जलिः प्रसन्नमनसस्ते मे सत्यां कुर्वन्तु भारतीम्। अद्य स्वीकृतः विषयः अस्ति लघुमञ्जूषानुरोधेन कर्तृस्वरूपनिरूपणमिति कर्तृविचारः। तत्र सभायाम् उपस्थितान् सर्वान् अभिवन्द्य चिकीर्षितं किञ्चित् इह प्रतिपादयितुं प्रयत्नः क्रियते। पाणिनेराचार्यस्य अयं स्वभावः दृश्यते। सामान्य विशेषरूपेण अयम् आचार्यः शास्त्रं प्रणयति इति। तत् भाष्यकारः अपि एवं वक्ति कथं तर्हि मे शब्दाः प्रतिपत्तव्याः इति पस्पशान्निके प्रश्नं विधाय किञ्चित् सामान्य विशेषवल्लक्षणं प्रवर्त्यम् इति रूपेण येनाल्पेन यत्नेन महतो महतः शब्दोघान् प्रतिपद्येरन् इति। तर्हि उत्सर्ग अपवाद भावेन अयं पाणिनिः महर्षिः आचार्यः अस्य व्याकरणाख्यस्य शास्त्रस्य प्रवर्तनं करोति। तत्र अयमेकः विचारः कारकविचारः। कारकम् इति श्रवणानन्तरं
अवश्यं प्रतिबुध्यते कर्ता कर्म च करणं संप्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षट् इति कारकप्रभेदः ततः प्रागपि केचन विषयाः शास्त्रकारैः चर्चिताः किमिदं कारकं शक्तिर्भवति उत शक्तिमद्भवति इति विषये शक्तिः कारकं वा उत शक्तिमत् कारकम् इति विषयः सप्तमी पंचम्यो कारकमध्ये इति सूत्रस्य निरूपणावसरे कौमुद्यादिग्रन्थेष्वपि अल्पशः लभ्यते महाभाष्येऽपि अस्य उल्लेखः स्फुटः परिदृश्यते तत्र अद्य भुक्त्वा अयं द्वेः द्व्यहाद्वा भोक्ता इति उदाहरण निरूपण प्रसंगे भाष्यकारैः शक्तिः कारकम् इत्ययं पक्षः प्रतिपादितः स्वयम् अन्यः एव प्रपञ्चः शक्तेः कारकत्वं वक्तव्यम् उत शक्तिमतः कारकत्वम् इति विषये चर्चायाः अन्यः एव प्रपञ्चः तत्र सिद्धान्तभूतः शक्तिः कारकमिति तमेव अंशं मनसि संस्थाप्य अग्रे विचारः प्रवर्त्यते श्रुतं यथा उक्तं मया षट् कारकाणि कर्ता कर्म करणाधीनि अस्माकं मनसि यदा कारकं शब्दः श्रुतः तदैव राराजन्ते तत्र स्वक्रियायां स्वातन्त्र्येण विवक्षितः कर्ता फलाश्रयः कर्म क्रियासिद्धौ साधकं प्रकृष्टोपकारकं करणं यमुद्दिश्य किंचित् दीयते तत् संप्रदानं यतः प्रश्लेषः भवति तदपादानम् आधारः अधिकरणम् इति षड्विधानि कारकाणि सामान्यतः प्रतिपादितानि भवन्ति तत्र किं नाम कारकं तर्हि अत्र सर्वत्रापि कर्तृकारकं कर्मकारकम् इति सर्वत्र अनुस्यूतत्वेन कारकमिति शब्दस्तु अनुवर्तते तर्हि किं नाम कारकम् इति प्रश्ने प्राप्ते तत्रापि बहवः पक्षाः समुपस्थिताः भवन्ति यथा क्रियान्वयिकारकम् अनन्तरं क्रियाजनकं कारकं क्रियान्वित प्रत्ययार्थान्वयित्वं कारकत्वम् इत्येवं रूपेण बहवः पक्षाः समुपस्थिताः भवन्ति अद्यत्वे मया प्रतिपाद्यः विषयः वर्तते कर्तृकारकमिति तर्हि मया किं क्रियते क्रियान्वयिकारकम् इत्युच्यमाने कारकाणां भावनान्वयः इति वाक्येन सह एकवाक्यतायां क्लेशो भवति इति सामान्य युक्तिं स्वीकृत्य क्रियाजनकत्वं कारकत्वम् इत्येव स्वीकृत्य अग्रे विषयः प्रवर्त्यते यतोहि कारकाणां भावनान्वयः इत्यत्र कारकं नाम क्रियाजनकम् अथवा क्रियान्वयि इति प्रश्नद्वयं यदि प्राप्नोति तर्हि क्रियान्वयि इति पक्षे स्वीक्रियमाणे क्रियान्वयीनां क्रियान्वयः इति तत्र अर्थः स्यात् तर्हि अस्याः पङ्क्तेः अन्वयानुरोधेन सामान्ययुक्त्या क्रियाजनकत्वं कारकत्वम् इत्ययं पक्षः उपस्थाप्यते तमेव पक्षं सामान्यतः स्वीकृत्य अग्रे अहं तर्हि क्रियाजनकत्वं कारकत्वम् इति अर्थः कथं लब्धः इति चेत् कारकमिति सूत्रे कारके इत्यत्र भाष्यकारैरिदम् उक्तं कारकमिति महतीयं संज्ञा क्रियते तत्र महत्याः संज्ञायाः करणे इदं प्रयोजनं यथा अन्वर्थ संज्ञा विज्ञायेत करोति इति कारकम् इत्युक्तम् तर्हि तत्र करोति इति कारकम् इति निरूपणावसरेऽपि एका पङ्क्तिर्दृश्यते सामान्यभूता क्रिया वर्तते तस्याः निर्वर्तकं कारकम् इति निर्वर्तकम् इत्यस्य उत्पादकम् इत्यर्थः फलति किञ्च कारकम् इत्यत्र कृधातोः णुबुल् प्रत्ययः वर्तते स च कर्तरि विहितः वर्तते तर्हि कर्ता च क्रियाजनकः अतः क्रियाजनकत्वं कारकत्वम् इत्ययम् अंशः स्वरसतया संगतः भवति इति कृत्वा तमेव अंशं मनसि निधाय अग्रे विषयः प्रवर्त्यते एतानीमेव उक्तं कर्ता कर्म च करणम् इत्यादिकं कारकम् इति तर्हि तेषां क्रियाजनकत्वं कथम् इति तु प्रश्नः अवश्यम् उत्पद्यते एव
तर्हि तत्र तावत् तद् वक्तव्यम्। कथं तेषां कर्मादीनां कर्तुस्तावत् प्रसिद्धं क्रियाजनकत्वं, कथं कर्मादीनां क्रियाजनकत्वं प्रतिपाद्यते। तेषां कारकत्वं यद्यपेक्षितं तर्हि क्रियाजनकत्वं प्रतिपाद्यं, तत् कथमुच्यते इति चेत् पचनक्रिया दृष्ट्या देवदत्तः तण्डुलं पचति इति किञ्चित् वाक्यमस्ति चेत् तत्र पचनक्रिया दृष्ट्या पाकक्रियोत्पत्तौ उत्पत्त्यनुकूलव्यापाराश्रयत्वेन देवदत्तः कर्ता क्रियायाः सः उत्पादकः। तथैव अग्रे तण्डुलादिकर्मणि विक्लृत्याधाररूपो व्यापारः वर्तते। अतः विक्लृत्याधाररूपव्यापारजनकत्वेन तेषां तण्डुलादीनां कर्तृत्वम्। इन्धनादौ ज्वलनादि व्यापारः वर्तते। तद् व्यापारेण ते प्रधानक्रियां विक्लृत्तिं निष्पादयन्ति इत्यतः तेषामपि कारकत्वम्। एवं स्थाल्यादौ तण्डुलधरणानुकूलव्यापारः वर्तते। यदि स्थाली तण्डुलं न धरति तर्हि पाकः कर्तव्यः एव न स्यात्, कर्तुमेव न शक्येत। अतस्तेषामपि कारकत्वं सम्पद्यते। तर्हि एतेषां यथा कारकत्वमस्ति तथैव तर्हि सम्प्रदाने अपादाने च कथम् इति चेत् तत्र सम्प्रदाने तावत् यः गृह्णाति सः अस्तु इति अनुगृहीतो भवति। दीयते यदा तदा यदि न गृह्णाति सः तर्हि तथा क्रिया तत्र परिपूर्णैव न भवति। अतः तस्य अनुमतिदानकरणत्वेनैव कर्तृत्वं तस्यां क्रियायां सिद्ध्यति। अपादानस्य कथम् इति चेत् अवधिभावोपगमत्वेन वृक्षात् पर्णं पतति इत्यत्र विश्लेषः यः जायते तत्र वृक्षः अपि स्वात्मानं यदि अवधित्वेन न गृह्णाति तर्हि तत्र पर्ण वृक्षयोः मध्ये विश्लेषः एव न जायेत। तस्मात् अवधिभाव उपगमत्वमेव तत्र वृक्षस्य व्यापारः। तद् व्यापारेण तत् प्रधानक्रियां निर्वर्तयति इत्यतः तदपि किञ्चित् क्रियाजनकम् अतः कारकम् इत्युच्यते। तर्हि सर्वाणि अपि इमानि स्वस्वक्रियाद्वारा अर्थात् अवान्तरा अन्या अन्या क्रिया भवति, तां क्रियाम् आदायैव अन्यं प्रधानक्रियां जनयन्ति इत्यतः तेषां सर्वेषां स्वस्वव्यापारे कर्तृत्वमप्यस्ति। परक्रियानिरूपितत्वेन कर्मकरणादि संज्ञाः तत्र उत्पन्नाः भवन्ति इति हेतोः एतेषु अवश्यं क्रियाजनकत्वम् अस्ति। अतः क्रियानिष्पादकत्वं कारकत्वम् इत्येव, अर्थात् क्रियाजनकत्वं कारकत्वम् इत्येव अस्माभिः प्रायशः सिद्धान्तभूतत्वेन पक्षः आदृतो भवति। तत्र हरिकारिकापि प्रमाणं निष्पत्तिमात्रे कर्तृत्वं सर्वत्रैवास्ति कारके इति। तथा निष्पत्तिमात्रे कर्तृत्वम् इति कथनात् सर्वाण्यपि कारकत्वेन व्यपदिष्टानि क्रियाम् अवश्यं जनयन्त्येव इति स्वीकर्तव्यं भवति। तर्हि ब्राह्मणस्य पुत्रं पन्थानं पृच्छति इति वाक्ये ब्राह्मणस्य कुतो कारकत्वं न इति कश्चन सन्देहः। यतोहि सः अपि क्रियाम् उत्पादयेत् खलु इति चेत् तत्र यथा अस्माभिः कारणं नाम किमिति चिन्त्यमाने कार्यनियतपूर्ववृत्ति इति स्वीक्रियते। तत्र अन्यथा सिद्धिशून्यत्वे सति इत्यादिना यथा परिष्क्रियते तथा अत्रापि ब्राह्मणस्य पुत्रेण पृच्छक्क्रियायाम् अन्यथा सिद्धत्वेन तस्य कारकत्वं व्यपगतं भवति। अतः सः कारकम् इति न परिगण्यते। अतः तत्र शेषे षष्ठी विभक्तिः उच्चार्यते। अस्तु भवतु, क्रियाजनकत्वं कारकत्वम् इत्युक्तं, तर्हि कर्तरि तदस्ति वा इति चिन्त्यमाने कर्तरि तु वर्तते। तर्हि कर्ता अपि क्रियाजनकः। तर्हि क्रियाजनकत्वं कारकत्वम् इति कर्तरि वर्तते। तर्हि भवता कारकमित्यनेनैव क्रियाजनकः इत्यर्थः उक्तः। तर्हि कर्ता इत्यनेन कः अर्थः उच्यते? यतोहि कर्तृकारकम् इति पदं श्रूयते। तर्हि कर्तृकारकम् इति कथनकाले कर्ता इत्यस्य क्रियाजनकः इत्यर्थश्चेत्
अग्रे कारकमित्यस्यापि क्रियाजनकः इत्यर्थश्चेत् क्रियाजनकः इति बोधः खलु। तर्हि किं तत् कर्तृकारकं नाम इति प्रश्नः अवश्यं समुत्थितो भवति यदा क्रियाजनकं कारकम् इति पक्षः आदृतः। तस्मात् एतादृशव्यवहारस्य अवश्यं सिद्धिर्वक्तव्या। अतः एव पाणिनेः सूत्रम् अवश्यं तत्र द्रष्टव्यं भवति स्वतन्त्रः कर्ता इति। अतः अन्वर्थसंज्ञायां सामान्येन दृश्यमाने कर्ता इत्यस्य अर्थः अन्यः अवगम्येत कर्तृकारकम् इत्यादि व्यपदेशेषु। अतः अस्माभिः अवश्यं तद् ज्ञातव्यम्। इह कर्तृशब्दस्य क्रियाजनकः इत्यर्थो न किन्तु स्वतन्त्रः इत्यर्थः। अतः तत् सूत्रं स्वतन्त्रः कर्ता। अतः स्वतन्त्रः कर्ता इत्युक्तं न तु क्रियाजनकः कर्ता। सूत्रमपि स्वतन्त्रः कर्ता इत्येव वर्तते। यदि क्रियाजनकः कर्ता इत्युच्येत तर्हि कर्तृशब्दस्य क्रियाजनकः इत्यर्थः स्यात्, कारकमित्यस्यापि क्रियाजनकः इत्यर्थः इति कृत्वा उक्तार्थस्य किं पुनरावृत्तिप्रसङ्गः स्यात्। इदानीं तथा नास्ति, सूत्रं स्वतन्त्रः कर्ता इति कृतं, तस्मात् क्लेशः न। तर्हि किं तत् स्वातन्त्र्यम् इति वक्तव्यम्। तर्हि स्वातन्त्र्यं नाम स्वं तन्त्रम् इति विभज्यते। तत्र स्वं प्रधानम् इत्यर्थः। स्वप्रधानः, स्वतन्त्रः इति शब्दस्य स्वप्रधानः इत्यर्थः। कोशेऽपि अयमर्थः वाचस्पत्यादिषु प्रसिद्धतया एव दृश्यते, प्रधान इत्यर्थः इति। तर्हि स्वप्रधानः इत्यर्थः। स्वमात्मा तन्त्रं प्रधानं यस्य सः स्वतन्त्रः इति विग्रहः। अतः क्रियानिष्पत्तौ यः प्रधानः सः स्वतन्त्रः इति पदेन अभिधीयते। अतः न क्रियाजनकः स्वतन्त्रः किन्तु क्रियानिष्पत्तौ प्रधानः स्वतन्त्रः। तर्हि किं तत् स्वातन्त्र्यं नाम? लोकव्यवहारे स्वतन्त्रशब्दस्य अन्यार्थे प्रयोगः अस्ति। यथा वयं निष्पत्तिं वदामः तदर्थे प्रयोगो नास्ति। तर्हि प्रकृते व्याकरणशास्त्रे तत् स्वातन्त्र्यं कीदृशं? यच्च कर्तुः कर्तृतां साधयति इति चेत् कर्तृप्रत्ययसमभिव्याहारे व्यापारतावच्छेदकसम्बन्धेन तद्धात्वर्थनिष्ठ विशेषता निरूपित प्रकारताश्रय तद्धात्वर्थाश्रयत्वम् इह स्वातन्त्र्यं विवक्षितम्। तर्हि तत्र दलानि वर्तन्ते। कर्तृप्रत्ययसमभिव्याहारे इति एकं, व्यापारतावच्छेदकसम्बन्धेन इति द्वितीयं, तद्धात्वर्थनिष्ठ विशेष्यता निरूपित प्रकारता अनाश्रय तद्धात्वर्थाश्रयत्वम् इति च वर्तते। तत्र देवदत्तस्तण्डुलं पचति इति तिप्रत्ययः कर्तृप्रत्ययः। तस्मिन् तिप्रत्यय कर्तृप्रत्यय समभिव्याहारे तद्धात्वर्थनिष्ठ विशेष्यता भवति व्यापारे, तन्निरूपिता प्रकारता भवति फले इत्यतः धात्वर्थनिष्ठ विशेष्यता आश्रयत्वं भवेत्, तन्निरूपित प्रकारता अनाश्रयत्वं च भवेत्। तादृशे कर्तृसंज्ञा प्रवर्तते इति। तर्हि अत्र पचधातोरर्थः विक्लृत्यनुकूलव्यापारः, फलं विक्लृतिः। तर्हि देवदत्तस्तण्डुलं पचति इत्यत्र एकः निमिषः। तत्र भवद्भिः इदानीं यः परिष्कारः उक्तः, कुत्र कस्य पदार्थस्य अन्वयः? तद्धात्वर्थनिष्ठाया एवं रूपेण किञ्चित् भवन्तः, यतः तत्र प्रकारता अनाश्रयत्वे सति धात्वर्थाश्रयत्वम् इत्यर्थः तत्र स्फुटं भवेत्। अतः किञ्चित् कुत्र कस्य अन्वयः इति किञ्चित् उक्त्वा अग्रे गच्छन्ति चेत् देवदत्तस्तण्डुलं पचति इति अत्र ति इति कर्तृप्रत्ययः। तर्हि ति इति कर्तृप्रत्ययसमभिव्याहारे पचधात्वर्थो भवति विक्लृत्यनुकूलव्यापारः विक्लृतिरूपफलञ्च, तन्निष्ठ विशेष्यता विक्लृत्यनुकूलव्यापारे, तन्निरूपिता प्रकारता विकृतिरूपे फले, तादृश फल अनाश्रयत्वे सति धात्वर्थः यः अवशिष्टः विकृत्यनुकूलव्यापारः इति तदाश्रयत्वं प्रकृते देवदत्ते वर्तते। तस्मात् देवदत्तः कर्ता इत्यन्वयो भवति। अत्र इतोप्येकं दलं योजितं व्यापारतावच्छेदकसम्बन्धेन इति। तथा
येन सम्बन्धेन यद् अस्ति इत्युच्यते तन्निष्ठा अधेयता तत्सम्बन्धावच्छिन्ना इति न्यायानुरोधेन इतर सम्बन्धेन अर्थात् कालिक सम्बन्धेन करणे अपि व्यापारः अवश्यं वर्तते। अतः तत्र करणे कर्तृसंज्ञायाः कर्तृलक्षणस्य अतिव्याप्तिर्न भवेदित्यतः अत्र व्यापारतावच्छेदकसम्बन्धः उक्तः। स च अत्र समवायः इति हेतोः तादृशसम्बन्धेन विवक्षितः कर्तैव भवति देवदत्त एव भवति करणादिषु अतिव्याप्तिर्नास्ति इति लक्षणे समन्वयो भवति। पाणिनिना तावत् नेदं लक्षणं प्रणीतं, तेन तु सूत्रमेव रचितं स्वतन्त्रः कर्ता इति। विशेषदलं किमर्थं? विशेषदलं व्यापाराश्रयत्वम् इति विशेषदलं न प्रकारता अनाश्रयत्वे सति व्यापाराश्रयत्वम् इत्युक्तं खलु। व्यापाराश्रयत्वस्य किं प्रयोजनं? तद् यदि व्यापाराश्रयत्वं नोच्यते इतरत्र अतिव्याप्तिः, व्यापार अनाश्रय करणादिषु अतिव्याप्तिरस्ति। यतोहि करणे तद्धात्वर्थव्यापाराश्रयत्वमपि नास्ति, अतः तत्र पुनरधिव्याप्तिः, तत्र धात्वर्थाश्रयत्वमपि नास्ति। प्रकृत फले अतिव्याप्तिस्तु अस्त्यैव, धात्वर्थाश्रयत्वमात्रोक्तो फले अतिव्याप्तिः। तदेव तत्र धात्वर्थनिष्ठ विशेषतानिरूप्त प्रकारता अनाश्रयत्वम् अन्यत्रापि विद्यते, अतः तत्र अतिव्याप्तिवारणार्थं धात्वर्थ। तर्हि क्रियायां वृत्तिस्तु एतावदेव लिख्यते, क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः कर्ता स्यात् इति। तर्हि क्रियायां स्वातन्त्र्येण अर्थात् अत्र किञ्चित् अस्माभिः विश्लेषणीयं। क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः इति तत्र एकं पदं विशेषरूपेण लिख्यते। स्वतन्त्रः कर्ता इत्यत्र स्वतन्त्रशब्दस्य स्वातन्त्र्यम् इत्यर्थः विहितश्चेत् कर्ता इत्युक्ते क्रिया अवश्यं भवेत् कारकमिति कृत्वा क्रियायां स्वातन्त्र्यम् इति च लभ्येत। तत्र विवक्षित इति शब्दः किमर्थम् उपादीयते इति तु किञ्चित् द्रष्टव्यं भवेत्। यतोहि स्थाली पचति, तण्डुलानि पचन्ति, काष्ठानि पचन्ति इत्येवं यथा देवदत्तः पचति इति प्रयोगः तथा प्रयोगः लोके दृश्यते। तर्हि ईदृशाणां प्रयोगाणां साधनार्थमेव दीक्षितः तथा वृत्तिं लिखति क्रियायां स्वातन्त्र्येण विवक्षितः अर्थः। विवक्ष्यते यदा यत्र तत्तदा करणं स्मृतम् इति किञ्चित् कारिकायाम् एका पङ्क्तिर्वर्तते, तत्रापि सः तद् उल्लिखति। किं कारकं कदा किं भवति, अर्थात् किं कदा किं कारकम् इत्यत्र नियमः कर्तुं न शक्यते। यथा गौः सर्वं प्रति गौरेव भवति, तथा विशेषणं सर्वं प्रति विशेषणं भवेत् इति नियमो नास्ति। तथैव कारकं सर्वं प्रति तदेव कारकं भवेत् इत्यपि नियमः कर्तुं न शक्यः। अतः एव विवक्षितम् इति च पदं योजितम्। अतः यदा वयं स्थालीनिष्ठव्यापारं प्रकृतपचधात्वर्थत्वेन विवक्षामहे तदा स्थाली स्वतन्त्रा भवति। अतः स्वातन्त्र्येण विवक्षितः अर्थः कर्ता, कर्तृत्वात् तस्मिन् प्रथम अभिहिते कर्तरि प्रथमा तस्मात् स्थाली पचति इत्ययं व्यपदेशः उपपद्यते। तत्र भाष्यमपि प्रमाणं कारके इति सूत्रे भाष्यकारैः एषः विचारः कृतः, इमे प्रयोगाः कथं साधनीयाः। यतोहि पचति इत्यस्य तावत् विकृत्यनुकूलव्यापारः इति प्रसिद्धतरो अर्थः श्रूयते। तर्हि स्थाली पचति इत्यत्र विकृत्यनुकूलव्यापारे आश्रियमाणे विकृत्यनुकूलव्यापारः न स्थाल्यामस्ति, तस्मात् तस्य कर्तृत्वं न भवितुमर्हति। अतः कोऽसौ प्रतिकारकं क्रियाभेदः पचादीनाम् इति कश्चन प्रश्नः पृष्टः। कोऽसौ प्रतिकारकं क्रियाभेदः पचादीनाम्? तत्र उत्तरं दत्तम्, अधिश्रयण उदकासेचन तण्डुलावपन एदोधकर्षण क्रियाः प्रधानस्य कर्तुः पाकः इति। तर्हि एवं कर्मणः कः पाकः, करणस्य कः पाकः इति च भाष्यकारेरुक्तम्। यदा वयं यन्निष्ठक्रियां तद्धातर्थत्वेन विवक्षां कुर्मः तदा सः कर्ता भवति। यथा इदानीं स्थाली पचति इति वाक्यं प्रयोक्तव्यं चेत्
स्थाल्याः तत्र तण्डुलधरणानुकूलः यः व्यापारः सः एव पच धातोरर्थः। धातूनाम् अनेकार्थत्वम् अवश्यमेव अतः अभ्युपगन्तव्यं भवति। अत्र इदानीं पच धातुरेव विकृत्यनुकूलव्यापारं यथा देवदत्तः पचति इत्यत्र वदति तथा इह तण्डुलधरणानुकूलव्यापारमेव कथयति। अत्र भाष्ये अपरापि पङ्क्तिर्वर्तते। एवं तर्हि स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतन्त्रा। तर्हि एताः पङ्क्तयः एतम् अंशं स्फुटं गमयन्ति। यन्निष्ठः व्यापारः धात्वर्थत्वेन विवक्षितो भवति सः स्वतन्त्रपदेन विधीयते। अतः धात्वर्थव्यापाराश्रयत्वं कर्तृत्वम् इति सामान्यतया एव वयं वक्तुं शक्नुमः। तत्र अधिव्याप्ति निराकरणार्थत्वेन तथा परिष्कारः क्रियते। तदानीम् इतोपि परिष्काराः अपि कर्तुं शक्याः स्युः। अतः स्वातन्त्र्यं नाम किम् इति पृष्टे प्रकृतधात्वर्थव्यापाराश्रयत्वं। तर्हि यथा स्थाली पचति, अग्निः पचति, एधांसि पचन्ति, तण्डुलः पच्यते स्वयमेव इत्यादि प्रयोगाः अतः सिद्धाः भवन्ति। यदा तु तत्र अपरापि पङ्क्तिर्वर्तते कर्तृस्थे कथ्यमाने परतन्त्रा पंक्तिः। एवं तर्हि स्थालीस्थे यत्ने पचिना कथ्यमाने स्थाली स्वतन्त्रा कर्तृस्थे कथ्यमाने स्थाली परतन्त्रा इति पंक्तिः। तर्हि यदि स्थाली पचति इति प्रयोगः, एधांसि पचन्ति इति प्रयोगः, तर्हि देवदत्तः काष्ठैः स्थाल्यां पचति इति कथं प्रयोगः? इमे सर्वेपि कर्तारश्चेत् एतेषां कर्तृत्वम् अपहाय करणत्वम् अधिकरणत्वादिकं कथम् इति प्रश्नस्तु समुपस्थितो भवति। अतः तत्र पङ्क्तिः भाष्यकारैः स्वयं लिखिता कर्तृस्थे कथ्यमाने परतन्त्रा। यदा अन्यदीयः व्यापारः, अन्यदीयो नाम इदानीं देवदत्तनिष्ठः व्यापारः पचिना विवक्षितो भवति तदानीम् अन्ये ये स्थाली वा भवतु, तण्डुलं वा भवतु, अग्निर्वा भवतु, काष्ठानि वा, ते सर्वे परकीयाः भवन्ति, पराधीनाः भवन्ति। अतः तदीयः व्यापारः कर्त्रा धातुना नोक्तः इति कृत्वा ते परतन्त्राः करणादिसंज्ञां प्राप्नुवन्ति। अतः एव एकः एव धातुः यदीयं व्यापारम् उच्चारयति तदनुरोधेन तत्तत्कारकाणां विपर्ययः जायते। अयञ्च कर्ता त्रिविधो भवति। कर्तृविचारः इति कृत्वा तदपि किञ्चित् शुद्धः कर्ता, यथा मया हरिः सेव्यते, कर्मणि प्रयोगः किमर्थः इति चेत् कर्तरि विहिता विभक्तिस्तृतीया तद्दर्शनार्थं शुद्धः मया हरिः सेव्यते। प्रयोजको हेतुः हरिणा कार्यते। अत्र तत्प्रयोजको हेतुश्च इत्यनेन हेतुसंज्ञा विशिष्टः अयं कर्ता। कर्मकर्ता अपरः गतिबुद्धि इत्यादिना विहितः। गमयति कृष्णं गोकुलम् इत्यादिषु इत्येवं त्रिविधः कर्ता भवति। किमर्थम् एतद् वच्मि इति अग्रे निरूपयामि। तर्हि प्रकृतधात्वर्थव्यापाराश्रयत्वम् इति एतावत् अस्माभिः कर्तुः लक्षणं सामान्यतया स्वीकर्तुं शक्यम्। तर्हि तत्र प्रकृतधात्वर्थत्वं किमर्थम् इति चेत् अन्यत्र अतिव्याप्तिर्न भवेत्, करणादिषु अतिव्याप्तिर्न भवेत्। धात्वर्थः किमर्थम् इति चेत् धात्वर्थव्यापाराश्रयत्वम् इत्यत्र व्यापारपदं किमर्थम् इति चेत् धात्वर्थः फलं व्यापारः इति द्वयम् इति वैयाकरणाः। कर्मणि अतिव्याप्तिर्न भवेत् यतोहि फलमपि धात्वर्थः। केवलं व्यापारः व्यापाराश्रयत्वम् इति केवलं किमर्थं न उच्यते इति चेत् करणे अतिव्याप्तिर्न भवेत्। अतः प्रकृतधात्वर्थव्यापाराश्रयत्वम् इति सामान्यतया कर्तुः लक्षणं परिष्क्रियते, सामान्यतया उच्यते। परन्तु मञ्जूषाकर्त्रा नागेशेन तु इमे सर्वेपि अंशाः परित्यक्ताः। तेन अन्यः एव कश्चन विषयः उक्तः, तद्धात्वर्थीय कारकचक्र प्रयोक्तृत्वं स्वेच्छादीन प्रवृत्तिनिवृत्तिकत्वं वा स्वातन्त्र्यम् इति वदति। इदम् अत्यन्तं प्रचुरम्, अर्थात् अयं विषयः वस्तुस्थित्या सर्वस्यापि मनोगोचरो भवति। तद्धात्वर्थीय कारकचक्र प्रयोक्तृत्वम् इत्यस्य कः अर्थः? प्रकृतः यः धातुः तेन धातुना उपपाद्या या क्रिया, तस्याः क्रियायाः उत्पादने यानि यानि कारकाणि अपेक्षितानि तेषां यः नियोजको भवति सः कर्ता।
तर्हि देवदत्तः काष्ठैः तण्डुलं स्थाल्यां पचति इति वाक्ये क्वाच धातोः विकृत्यनुकूलव्यापारः विकृतिः इत्यर्थः। तर्हि तादृशक्रिया निर्वृत्त्यर्थं स्थालीम् अधिकरणत्वेन अग्निं करणत्वेन तण्डुलानां कर्मत्वेन नियोजनं यः करोति सः कर्ता। तर्हि कारकचक्रमेतत् कारकचक्रस्य प्रयोक्ता प्रयोजकः यः भवति सः कर्ता इति एकं लक्षणं। द्वितीयं स्वेच्छाधीन प्रवृत्ति निवृत्तिकत्वं। तर्हि स्वेच्छया यः क्रियायां प्रवृत्तिं वा निवृत्तिं वा अर्हति सः कर्ता इत्युच्यते। अग्रे इदम् अत्यन्तं स्फुटं भवति उदाहरणैः। कारकचक्रप्रयोक्तृत्वम् इत्युक्तं खलु, तत्र कारकत्वेन कर्तुः ग्रहणं भवति चेत् तस्य स्वस्य स्वप्रयोक्तृत्वम् इति सम्भवति वा, अथवा कर्तृतिरिक्तकारकचक्रप्रयोक्तृत्वम् इति वक्तव्यं वा? वक्तव्यं न भवेदाचार्य, यतोहि स्वात्मनि अपि स्वमेव प्रेरणाम् आधाय सः क्रियासु प्रवृत्तो भवति। यदि स्वस्मिन्नेव प्रेरणा नास्ति क्रियायां प्रवृत्तिर्न स्यात्, आत्माश्रयः न भवेत् वा, न भवेत् इति भावयामि। इतरथा यद्विषये लक्षणं प्रयुज्यमानमिति कृत्वा सः पृथक् कृतो भवति। तस्मात् स्वापेक्षया इतरकारकचक्रस्य प्रयोक्तृत्वम्। अग्रे हरिकारिका वर्तते, तत्र इमानि लक्षणानि कथं सिद्धानि भवन्ति इति विषये स्फुटम् अवबुध्यते। तत्र यथा सामान्यतः शक्तिलाभात् न्यग्भावापादनादपि तदधीन प्रवृत्तित्वात् प्रवृत्तानां निवर्तनात् अदृष्टत्वात् प्रतिनिधेः अविवेके च दर्शनात् आराधप्युपकारित्वे स्वातन्त्र्यं कर्तृतेष्यते इति हरिकारिका। अत्र बहूनि दलानि सन्ति कस्य कर्तृत्वम् इति वक्तुं। तत्र प्रथमं वर्तते प्रागन्यतः शक्तिलाभात्। तर्हि इतरकारकाणाम् अनपेक्षया स्वयं क्रियायां शक्त्याधानं करोति इति हेतोः अयं स्वतन्त्रः, तस्मादयं कर्ता। द्वितीयमस्ति न्यग्भावापादनादपि। यदि अयं यावत्पर्यन्तं यथा तत्र इतरप्राणिनां समवाये सर्वेपि प्राणिनः स्वात्मानं ज्येष्ठं मन्यन्ते, सिंहे समुपस्थिते तु ते सर्वे न्यकृताः भवन्ति, तद्वत् देवदत्तस्यास्य उपस्थितिपर्यन्तं सर्वाण्यपि कारकाणि स्वस्य कर्तृत्वं परिभावयन्ति, परन्तु देवदत्ते तत्र उपस्थिते इतरेषां कारकाणाम् आत्माधीनतां सम्पाद्य सः तेषां कर्तृत्वं निराकरोति, अर्थात् कर्तृसंज्ञां निराकरोति, स्वातन्त्र्यम् अपहरति। तस्मात् इतरकारकाणां न्यग्भावापादनात् अयं स्वतन्त्रः। तृतीयं तदधीन प्रवृत्तित्वादिति तृतीयः हेतुः। अर्थात् करणादयः ये सन्ति ते कर्त्रायत्तव्यापाराः भवन्ति। कर्ता तु फलार्थम् ईहमानः स्वयं व्यापारवान् भवति इति हेतोः तस्य स्वातन्त्र्यम्। अनन्तरं चतुर्थं वर्तते प्रवृत्तानां निवर्तनात् इति। यदा क्रियायाः निष्पत्तिर्भवति भवद्भिः एतत् स्वतः अवश्यम् अनुभोक्तुं शक्यते। मात्रा चुल्युपरि अन्नार्थं सर्वं सज्जीकृत्य स्थापितम् अन्ने निष्पन्ने माता स्वयं गत्वा अग्नेः निर्वापं करोति। तर्हि क्रियायाः निष्पत्तेः क्रियाफलस्य निष्पत्तेरनन्तरं करणादीनां व्यापारात् विमुखतां सम्पादयति। अतः अतिप्रवृत्तानां करणादीनां निवर्तकः अयं भवति इति कृत्वा अयं स्वतन्त्रो भवति। पंचमः अनन्तरम् अदृष्टत्वात् प्रतिनिधेः। यथा सर्वाभावे पालाशः इति पालाशः सर्वस्य प्रतिनिधिर्भवति मीमांसे, अथवा सोमाभावे पूतीकः दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यादिषु सर्वत्रापि प्रतिनिधिर्दृश्यते। परन्तु कर्तृविषये एवं प्रतिनिधिः कोऽपि भवितुं नार्हति। कर्ता स्वयं कर्त्रैव, तत्र प्रतिनिधिः इति कश्चन भवितुं नार्हति। अविवेके च दर्शनात् कारकान्तराभावेपि अयं तु कर्तृत्वेन भवितुं शक्नोति। यथा अस्ति इति क्रिया वर्तते, देवदत्तः अस्ति, अस्यां क्रियायां
अन्यकारकस्य निरपेक्षत्वेनैव देवदत्तः स्वतन्त्रः कर्ता भूत्वा तिष्ठति। अतः सः स्वतन्त्रः भवति, सः कर्ता इत्यत्र अयमपि हेतुः। अन्तिमं दलं विशिष्टं दूरादप्युपकारित्वे। अयं वस्तुस्थित्या कार्यं नैव करोति। यः कर्ता सः स्वयं वस्तुस्थित्या कार्यमेव न करोति, अथापि सः स्वतन्त्रः कर्ता इत्युच्यते, क्रियायां प्रधानः इत्युच्यते। यतोहि रामः बाणेन रावणं हन्ति इति वाक्ये रामः कुत्र रावणं हन्ति? बाणः खलु रावणं हन्ति। तर्हि अत्र रावण प्राणवियोगरूपक्रियायां रामः साक्षात् क्रियां नैव करोति, अथापि रामस्य कर्तृत्वं कुतः? अयं दूरादप्युपकारकश्चेदपि एते सर्वे गुणाः पूर्वोक्ताः तस्मिन् सन्तीति हेतोः तस्य अवश्यं कर्तृत्वं वक्तव्यम् इत्याशयः। तर्हि अत्र इतोपि संशयः उत्पद्यते एव। अदृष्टत्वात् प्रतिनिधेः इति एका पङ्क्तिरस्ति। अन्येषां कारकाणां विषये प्रतिनिधिर्वर्तते, कर्तृविषये नास्ति इति। परन्तु वयं लोके इदं व्यवहारं पश्यामः। मत्स्थाने भवान् अद्य कर्म करोतु इति यजमानः ब्राह्मणम् आहूय तस्मै स्वस्थाने उपावेश्य कर्म कारयति। तर्हि तस्य फलं कः अनुभवति? यजमानः एव अनुभवति। तर्हि यजमानः कर्ता यदि न स्यात् तर्हि क्रियाफलभातृत्वं यजमानस्य न स्यात्। तर्हि अदृष्टत्वात् प्रतिनिधेः इति पङ्क्तिर्वर्तते, परन्तु इह कार्यं तु याजनं तु यजनक्रिया निर्वहणं तु ब्राह्मणः करोति। कथं तर्हि यजमानस्य कर्तृत्वम् इति प्रश्ने तत्र अतः अयं प्रश्नः अवश्यम् उत्पद्यते यत् अदृष्टत्वात् प्रतिनिधेः इति कथं योजनीयम् इति। ममापि अयं सन्देहः पूर्वम् आसीदेव। अत्र कथम् इति चेत् कर्त्रन्तरं तु यस्य प्रतिनिधिर्नेष्यते तस्य अर्थिनः समर्थस्य पर्युदस्तस्य अप्रतिषिद्धस्य क्रिया निर्वृत्तिं प्रति प्रवृत्तेः। अर्थात् तदिति तत्र एतस्य एतस्याः कारिकायाः निरूपणावसरे वाक्यपदीये उल्लिखितमस्ति। अर्थात् यः कोऽपि तत्र कर्तृत्वेन अभिमतो भवति सः स्वप्रेरणैव कार्यं करोति। तत्र एका कारिकापि प्रमाणं निमित्तेभ्यः प्रवर्तन्ते सर्व एव स्वभूतये अभिप्राय विशेषात्तु स्वार्थस्यैव हि सिद्धये। तर्हि तत्र यः प्रवृत्तः सः कर्ता किमर्थम् इति चेत् सः स्वस्य किञ्चित् स्वार्थं मनसि निधाय तस्मिन् कर्मणि स्वेच्छया एव प्रवृत्तो भवति। अतः स्वेच्छाधीन प्रवृत्तिनिवृत्तिकत्वं तस्मिन् वर्तते। अतः सः अवश्यं कर्ता भवत्येव इति वक्तव्यम्। तर्हि भवतामेव पङ्क्तिरेका वर्तते। देवदत्तः यज्ञदत्तं गुरुकुलं गमयति इति प्रयोगः वर्तते। अस्मिन् वाक्ये गमयति इत्यस्य प्रयोगे किं भवेत्? देवदत्तः कर्ता, यज्ञदत्तम् इति अयं प्रयोजककर्ता। अत्र इदानीं यज्ञदत्तः स्वतन्त्रः नास्ति खलु। भवदुक्तं स्वातन्त्र्यं यज्ञदत्ते नास्ति इति कश्चन सन्देहः स्यात्। परन्तु तत्र इदं भवद्भिर्ज्ञातव्यम्, अवश्यमेव लोके परिदृश्यते इति। अध्यापकेन प्रेरितोऽपि छात्रः अध्ययने न प्रवर्तते। कुतः? स्वतन्त्र एवासौ स्वक्रियायाम्। तर्हि यदि सः अवश्यं परतन्त्रः स्यात्, अध्ययनार्थं प्रेरितः सः छात्रः अवश्यम् अध्ययनं कुर्यात्। परन्तु एवं तु न दृश्यते लोके। तस्मात् सः स्वातन्त्र्यम् आवहति, स्वेच्छाधीन प्रवृत्तिनिवृत्तिकत्वं तस्मिन् अस्ति इति तु अवश्यम् अस्माभिरभ्युपगन्तव्यम्। तद्वदत्रापि देवदत्तः यज्ञदत्तं गुरुकुलं गमयति इति वाक्येऽपि यज्ञदत्तः यतस्तत्र स्वार्थोऽस्ति अत एव गच्छति। अतः स्वेच्छाधीन प्रवृत्तिनिवृत्तिकत्वम् अवश्यम् अत्र वर्तते। तर्हि इतरकारकवत् इत्युक्ते बाणः रामेण त्यक्तः, इतः परं बाणः अहं न गच्छामि इति विचिन्त्य इहैव स्थातुं नार्हति। परन्तु एवम् अयं प्रयोजकः न भवति। प्रयोजकस्य इतरकारकस्य च कश्चन व्यत्यासो अस्ति। प्रेरितोऽसौ यदि न करोति स्वतन्त्र एवासौ इति भाष्ये अतः पङ्क्तिः। अतः
तर्हि पुनरपि एकः सन्देहः कदाचित् एषापि पङ्क्तिः श्रूयते भवता उक्तमिति कृत्वा अहम् अत्र कार्यं करोमि न मे किञ्चित् अत्र प्रयोजनम् इति। एषा पङ्क्तिर्बहुधा श्रूयते भवता उक्तमित्यतः मया कृतम् अन्यथा अहं न करोमि स्म। तर्हि अस्यां क्रियायाम् एतादृशवाक्यप्रयोगसन्दर्भे सम्पन्नायां क्रियायाम् अस्य कर्तृत्वं कथम्? यतोहि अयं स्वेच्छया प्रवृत्त एव नास्ति, अन्यधीनः अयम् इति चेत् तत्रापि तदेव कारकं सा एव कारिका स एव श्लोकः स्मर्तव्यः। निमित्तेभ्यः प्रवर्तन्ते सर्व एव स्वभूतैः। तर्हि अस्याः क्रियायाः निर्वृत्तिसन्दर्भे एतत् क्रियाजन्यफलं यदस्ति तद् मम इष्टं नास्ति चेदपि अहं क्रियायां प्रवृत्तः इत्येव तस्य वाक्यस्य आशयः। अहं मम इच्छया न प्रवृत्तः इत्यस्यापि भवदुक्तमिति कृत्वा कृतवान् इत्यस्याः या क्रिया मया कृता तज्जन्यं यत् फलं तद् मम इष्टं नासीत् अथापि अहं कृतवान् इत्यत्रैव आशयः। परन्तु क्रियां स्वेच्छया न कृतवान् इति तु नाशयः। यतोहि अत्रापि उदाहरणमस्ति, कश्चित् छात्रः अध्ययनं नेच्छति परन्तु अध्यापकेन प्रेरितः सः अध्ययनं करोति। प्रेरितः इत्युक्ते अत्र केवलं प्रेरणा इति मात्रं यदा श्रूयते तदानीं चोदनं केवलं न, भर्त्सनमपि प्रेरणमेव। अध्यापकेन पीडितः सः अध्ययनं करोति। तर्हि अत्र छात्रस्य किञ्चित् इच्छा नास्ति अध्ययने, तर्हि कथम् अध्ययनं कृतं? तर्हि निमित्तेभ्यः प्रवर्तन्ते सर्व एव स्वभूतये इति नास्ति खलु इति प्रश्नः न कार्यः। यतोहि छात्रस्य अन्या स्वभूतिरस्ति, का? अध्यापकतर्जननिवृत्तिः। अतः योऽयम् अध्यापकः मां भर्त्सयति श्व आरभ्य सः तन्न कुर्यात् इति मनसि विभाव्य तादृशं किञ्चित् स्व इष्टं कल्पयित्वैव सः अध्ययने प्रवृत्तो भवति। तस्मात् स्वतन्त्रः कर्ता इत्येव सूत्रकरणस्य इमे सर्वेपि आशयाः प्रायः भगवतः पाणिनेः मनसि आसन् इति परिभाव्य गुरोर्मुखात् ये केऽपि विषयाः मया गृहीताः ते अत्र उपपादिताः। दृष्टान्तो नैव दृष्टस्त्रिभुवनजठरे सद्गुरोर्ज्ञानदातुः सर्पश्चेत् तत्र कल्प्यः सनयति यतहो स्वर्णतामसारं न स्पर्शत्वं तथापि श्रितचरणयुगे सद्गुरु स्वीय शिष्ये स्वीयं साम्यं विधत्ते भवति निरुपमः तेन वा लौकिकोऽपि इति वदन् स्वीयां पंक्तिं गुरोश्चरणे निवेद्य व्यापाराद् विरमामि। धन्यवादाः। धन्यवादाः आचार्य। तर्हि अनेनैव अस्माकं इदं व्याख्यानं समाप्यते। एवमेव प्रतिसप्ताहम् अस्माभिः शास्त्र सम्बद्धं किञ्चित् व्याख्यानम् आयोजयितुं यत्नः क्रियते। तत्र अद्य अत्यन्तं समीचीनतया व्याख्यानं कृतवद्भ्यः कार्तिक भागवत महाभागेभ्यः धन्यवादाः वितीर्यन्ते। एवमेव अन्ये ये केऽपि अत्र प्राध्यापकाः अस्मद्विश्वविद्यालयीयाः उपस्थिताः तेभ्यः सर्वेभ्यः अपि धन्यवादाः वितीर्यन्ते। तेषाम् उपस्थित्या अस्माकमत्र उत्साहः प्रवर्धते। एवमेव तत्र विशिष्य मार्गनिर्देशकेभ्यः पराग्जोशी महाभागेभ्यः अपि एवमेव अन्येभ्यः गुरुकुल प्राध्यापकेभ्यः अपि धन्यवादाः वितीर्य अत्र अद्य सभा इयं सम्पन्ना इति प्रकटीकृत्य विरमामि वस्त्रात्। अवश्यम् अवश्यम् अद्य समापयन्तु। अपि च अन्येपि प्राध्यापकाः एवमेव अग्रिमसप्ताहेषु एकैकं विषयमादाय मतम् उपस्थापयन्तु। बहु समीचीनः अयम् अद्यतन प्रयासः। कार्तिकस्य नैके शुभाशयाः। द्वितीयसप्ताहे तृतीयसप्ताहे इति कदाचित् छात्राः भवन्ति, कदाचित् श्रोतारः भवन्ति न भवन्ति चेदपि चिन्ता नास्ति। शास्त्रसेवा प्रवर्तताम् इति अस्माकम् एकं सङ्कल्पं स्वीकृत्य वयम् अग्रे गच्छामः। मूलस्थानम् अस्माकम् आचार्याः पेन्ना मधुसूदनवर्याः वस्तुतः अत्र अधिकारिणः शास्त्रार्थविचारे।
तेषां मार्गदर्शने वयम् एतत् कार्यम् अग्रेपि सम्पादयामः। अद्यतन आयोजननिमित्तं सर्वेभ्योऽपि धन्यवादाः। विशिष्य कार्तिकाय विरमामः। धन्यवादः। एवं शान्तिमन्त्रेण अद्य समाप्यते। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्ति शान्ति शान्तिः। धन्यवादः।